श्रीगुरुभ्यो नमः। ॐ श्रीमद्भगवद्गीता अथ गीतामाहात्म्यं पाठे समर्थः सम्पूर्णे ततोऽर्धं पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः। त्रिभागं पठमानस्तु गङ्गास्नानफलं लभेत् षडंशं जपमानस्तु सोमयागफलं लभेत् एकाध्यायं तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेच्चिरम्। अध्यायं श्लोकपादं वा नित्यं यः पठते नरः स याति नरतां यावत् मन्वन्तरं वसुन्धरे। गीताया श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौ-त्रीणेकं तदर्थं वा श्लोकानां यः पठेन्नरः चन्द्रलोकमवाप्नोति वर्षाणामयुतं ध्रुवम्। गीतापाठसमायुक्तः मृतो मानुषतां व्रजेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमम्। गीतेत्युच्चारसंयुक्तः म्रियमाणो गतिं लभेत् गीतार्थश्रवणासक्तः महापापायुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुवासः मोदते। गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयः देहान्ते परमं पदम्।